विश्वस्याभिनवोन्मेषान् दिव्यवाचा विवृण्वति सेयं साप्ताहिकी सद्भिः सेव्यतां संवितन्वति। अयि सुरभारती सेवकाः प्रियाः श्रोतारः, आकाशवाण्याः सुविशिष्टस्य संस्कृत साप्ताहिकी कार्यक्रमस्य अभिनवे अंकेऽस्मिन् भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनम् अंकम् आदाय समुपस्थितोऽस्मि अहं दिव्यानंद झा। वयं जानीमः यत् पृथिव्याम् अनेकानि रत्नानि विद्यन्ते, तेषु सुभाषितम् अन्यतमं रत्नं विद्यते। अद्य एतादृशमेव एकं रत्नम् आदाय उपस्थितास्ति मम सहयोगिनी लता। तर्हि श्रूयतां भवद्भिः। न सा सभा यत्र न सन्ति वृद्धा, वृद्धा न ते ये न वदन्ति धर्मम्। धर्मः स नो यत्र न सत्यमस्ति, सत्यं न तद्यच्छलमभ्युपैति। वह सभा नहीं है जहाँ वृद्ध न हो, वह वृद्ध नहीं जो धर्म न बताए, वह धर्म नहीं जिसमें सत्य न हो, और वह सत्य नहीं जिसमें छल हो। अहो, सत्यमेवोक्तं सत्यस्य विषये, सत्यं तु छलछद्मरहितमेव भवति। मित्राणि, सम्प्रति अग्रेसरामः प्रसङ्गप्रभागं प्रति। नवरात्र पर्वावसरे अखिल विश्व कल्याणाय निखिल जगत् परिपालयित्र्याः भगवत्याः दुर्गादेव्याः स्तवनं विदधाति अस्मदीय सहयोगी नरेन्द्र दत्तसेमवालः। यस्याः प्रभावमतुलम् भगवानन्तो ब्रह्मा हरश्च नहि वक्तुमलं बलं च। सा चण्डिकाखिल जगत् परिपालनाय नाशाय च शुभभयस्य मतिं करोतु। या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः। श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वम्। अयि अस्माकं जागरूकाः श्रोतारः, इदानीं प्रस्तूयते साप्ताहिको वैश्विकः वृत्तान्तः साप्ताहिकी वार्ताभागे। अद्य अखिल विश्वस्य साप्ताहिक्यो वार्ताः आदाय उपस्थितो वर्तते अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। प्रधानमन्त्री नरेन्द्र मोदी कोविड सूच्यौषधानुसन्धानोपलब्धतायाः समीक्षाम् अकरोत्। तेनोक्तं यत् सर्वेभ्यः नागरिकेभ्यः यथाशीघ्रं नियमित परीक्षण सौविध्योपलब्धिः अवश्यं स्यादिति। विश्व खाद्य दिवसावसरे प्रधानमन्त्रिणा नरेन्द्र मोदिना कृषि खाद्य संघटनस्य स्थापनायाः हीरक जयन्त्यां स्मारकमुद्रा प्रख्यापिता। राजमार्ग परिवहन मन्त्री नितिन गडकरी जम्मू कश्मीर लद्दाखयोः जोजिला सुरंग इति निर्माण कार्यस्य शुभारम्भम् अकरोत्। अनेन श्रीनगरोपत्यकायाः लेहस्य च मध्ये सदैव सम्पर्कोपलब्धिः भविष्यति। पाकिस्तानाय संवाद प्रस्ताव विषये भारतेन प्रोक्तं यत् पाकिस्तानाय संवाद प्रस्ताव प्रकरणं भारतेन निराकृतम्। विदेश मन्त्रालयस्य प्रवक्ता अनुराग श्रीवास्तवः प्रावोचत् यत् पाकिस्तानीयाधिकारिभिः भारतस्य आन्तरिक प्रकरणेषु हस्तक्षेप स्वभावः त्यक्तव्यः। स्वास्थ्य मन्त्रालयेन प्रतिपादितं यत् भारते कोविड संक्रमणात् स्वास्थ्यलाभमितिः अनवरतं समेधते। इदानीं स्वास्थ्यलाभमितिः 87.63% मिताधिका सञ्जाता। वित्तमन्त्री निर्मला सीतारमणः अन्ताराष्ट्रिय मुद्राकोषस्य मन्त्रिस्तरीयोपवेशने भागम् अभजत्। भारतीयार्थव्यवस्थायाः क्रियान्वयनाय तया आत्मनिर्भर भारताभियानस्य विवरणं तत्र उपस्थापितम्।
साप्ताहिक्यः वार्ताः अस्माभिः कर्णगोचरीकृताः। सुधी श्रोतारः, अद्य ज्ञान विज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते संस्कृत संस्कृति सेवकाः, कर्तव्यपरायणाः, नाना पुरस्कार समलंकृताः कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलपतयः आचार्याः शशिनाथ झा महाभागाः। इदानीं साधना शर्मणा साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति आचार्यवराणां विचारान्। अस्मिन् कार्यक्रमे अस्माकं समक्षे सन्ति कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलपतिवर्याः प्रोफेसर शशिनाथ झा महोदयाः। ये महान्तः वैयाकरणाः सन्ति। स्वागतम् आचार्याः भवताम् अस्मिन् कार्यक्रमे। प्रथमः वयं ज्ञातुमिच्छामः यत् भवतां संस्कृतभाषायाम् अभिरुचिः कथं वर्धिता? संस्कृतभाषायां मम बाल्यादेव अभिरुचिः वर्तते। यतोहि मम पिता वैदिकः, मम माता गीतगोविन्दं गायति। मधुरस्वरेण अहं श्रावं गातुं प्रवृत्तः। बाल्यकाले अक्षरज्ञानं नासीत्, किन्तु अमरकोश प्रथमकाण्डम् अभ्यस्तम् आसीत् पितुसकाशात्। तदनन्तरं ममाग्रजाः पण्डित हरिहर झा महोदय ते हितोपदेशं पाठितवान् अक्षराज्ञानावस्थायां। ततः प्रवृत्तिः जागरिता। अहं वर्षत्रयं यावत् सामान्य पाठशालायां प्राथमिक पाठशालायाम् अधीत्य ग्रामस्थ एव संस्कृतविद्यालये दीपग्रामे वर्तते तत्र अन्तेवासिरूपेण गुरुकुले जीवितः 8 वर्षदेशीयः आसम्। ततः प्रवृत्ति सर्वेषां विदुषां मध्ये कार्यं कृतम्, अध्ययनं कृतम्, एवमेव मम प्रवृत्तिः जागरिता। अस्तु आचार्याः भवद्भिः बहव्यः रचनाः कृताः। तत्र वयं ज्ञातुम् इच्छामः यत् संस्कृतशास्त्रे ज्ञानमपि अस्ति, विज्ञानम् अपि वर्तते। संस्कृतशास्त्रे सन्निहितं यत् ज्ञानं विज्ञानं च वर्तते, तस्मिन् विषये वयं किञ्चित् ज्ञातुम् इच्छामः। शब्दव्युत्पत्ति विषये मम अधिका रुचिः आसीत्। तद्विषये प्रारम्भादेव अनेके लेखाः प्रस्तुताः। तदनु मम रुचिः संस्कृतौ, भारतीय संस्कृतौ, मैथिल संस्कृतौ, मैथिल विदुषां कृते परिचयसंग्रहः एवं प्रकारेण कार्यं प्रारब्धम्। तदनु मम गुरवः साहित्य निष्णाताः आसन्। ते काव्यरचनायां मम साहाय्यं कृतवन्तः। अहं कविताम् अपि लिखितवान्, कथां लिखितवान् संस्कृतभाषा, निबन्धान् लिखितवान्। तदनन्तरं नाट्यरचनायां प्रवृत्तिः जाता। मम विद्यालये नाटकस्य आयोजनं भवति स्म। तत्र मञ्चने निर्देशने भागं गृहीतवान्। ततः आगत्य विश्वविद्यालये अपि यदा कदा मम अभिनयः अभूत्। एकदा वेणीसंहार नाटकस्य चतुर्थोऽङ्कः अभिनीतः रामकर्ण शर्मा महोदयेन कुलपतिवर्यैः पुरस्कृतो। नाटकस्य रचना मम वर्तते। आचार्याः, भवद्भिः उक्तं यत् भवन्तः दीपग्रामात् आयाताः सन्ति। दीपग्रामः अस्ति, ततः भवन्तः आगताः। तर्हि भवन्तः येऽपि सामान्याः छात्राः सन्ति तेषां कृते किं वदिष्यन्ति? यतोहि भवन्तः इदानीं कुलपतिवर्याः सन्ति, तर्हि छात्राणां कृते किं वदिष्यन्ति? छात्राः कुत्रापि अध्येतुं शक्नुवन्ति। ग्रामो वा भवतु, नगरं वा भवतु, तत्र परिश्रमः कर्तव्यः। श्रद्धावान् लभते ज्ञानं। मम गुरवः तत्र अन्तेवासिरूपेण सर्वविध ज्ञानं ददति। अहम् आदितः आरम्भकक्षातः आचार्यकक्षां यावत् तत्रैव महाविद्यालये अधीतवान्। विद्यावारिधिः अपि ततः एव कृतवान्। आचार्याः, आकाशवाण्या इदानीं संस्कृतसाप्ताहिकी कार्यक्रमः प्रारब्धः। अस्मिन् विषये भवन्तः किमपि वदिष्यन्ति वा? पूर्वं तु आकाशवाणी एव साधनम् आसीत्। तत्र संस्कृते समाचारवाचनं प्रारब्धं। संस्कृतजगति महान् हर्षः जातः। ग्रामीणक्षेत्रे वा अन्यत्र वा आकाशवाणी शृण्वन्ति। आचार्याः, महत्वपूर्णं समयरत्नं प्रदातुं धन्यवादाः। सुविख्यातानां संस्कृत संस्कृति सेवकानाम् आचार्य शशिनाथ झा वर्याणां प्रेरणा प्रदाने वचनानि श्रुत्वा वयम् आप्लाविताः जाताः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला आज करें, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे, चलो एक इरादा करते हैं, चलो कुछ वादा
अयि संस्कृत समाराधकाः आगच्छन्तु संस्कृत दिग्दर्शनी प्रभागे, यत्र विश्वस्मिन्नपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीय सहयोगी सुनील जोशी। मुख्यमन्त्रिणा योगिना आदित्यनाथेन संस्कृत विद्यालयानां व्यवस्थायाः सुदृढीकरणाय प्रदत्ताः निर्देशाः। तेनोक्तं यत् वर्तमानं प्रदेश प्रशासनं संस्कृत भाषायाः समुन्नतये कृतसंकल्पमस्ति। अग्रे तेन ट्वीट सन्देशे लिखितं यत् संस्कृत विद्यालयेषु अध्ययनरतानां विद्यार्थिनाम् आवश्यकतानुरूपं तेभ्य आवास भोजनादीनां व्यवस्था भवेत्। सन्दर्भेऽस्मिन् स्वयंसेवी संस्थाभिः किञ्च कॉर्पोरेट सोशल रिस्पांसिबिलिटी इति CSR कोषैः अपि सहयोगं स्वीकर्तुं शक्ष्यते। तिरुपति स्थितेन राष्ट्रिय संस्कृत विश्वविद्यालयेन 12 दिनांके राष्ट्रिय शिक्षा नीतेः विशेष सन्दर्भे संस्कृत शिक्षणम् इत्यस्मिन् विषये दिनद्वयव्यापिनी अन्तर्जालीया राष्ट्रिय संगोष्ठी आयोजिता। तत्र शिक्षामन्त्री डॉ रमेश पोखरियाल निशंकः मुख्यातिथित्वेन संस्कृतस्य लोकोपयोगितां प्रकटितवान्। कर्णाटक संस्कृत विश्वविद्यालयेन अध्यापकेभ्यः प्रगत कौशल ज्ञानाभिवृद्धये आयोजिता 7 दिनात्मिका अन्तर्जालीया अन्ताराष्ट्रिया कार्यशाला इयम् एक्सीलेंस इन क्रिएटिव थिंकिंग एंड रिसर्च फॉर संस्कृत फ्रेटर्निटी इति विषये समायोजिता आसीत्। अहमदाबाद स्थितस्य श्री गोविंद गुरु विश्वविद्यालयस्य गोधरा स्नातकोत्तर संस्कृत विभागेन वीरमगाम स्थितेन DCM महाविद्यालयेन च संयुक्त तत्त्वावधाने सद्य एव एकस्य अन्तर्जालीयस्य राष्ट्रिय संस्कृत कवयित्री समवायस्य आयोजनं साफल्येन विहितम्, यत्र विविधेभ्यः प्रान्तेभ्यः समायाताभिः 11 कवयित्रीभिः स्वरचितानि संस्कृत काव्यानि प्रस्तुतानि। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, अद्य दिल्ली विश्वविद्यालयस्य शोधच्छात्रः शुभम आर्यः अस्मदीय सहयोगिना युवकविना भट्टराय युवराजेन रचितं बालमनोगीतमेकं प्रस्तौति बालमनोवल्लरी प्रभागे। विकतारजन धरणी हसति गगनेति तरां च विभाति रवि। विकतारजनी धरणी हसति गगनेति तरां च विभाति रवि। कुरु नित्यविधिं शयनं त्यजरे समुदेति रवि सुतजाग्रे। कुरु नित्यविधिं शयनं त्यजरे समुदेति रवि सुतजाग्रे। मम नन्दनये विगतास्ति निशा भुवने वितता रवितिग्मकरा। मम नन्दनये विगतास्ति निशा भुवने वितता रवितिग्मकरा। निरताः निजकर्मसु सन्ति नराः शृणु जागरणस्य शुभः समयः। निरताः निजकर्मसु सन्ति नराः शृणु जागरणस्य शुभः समयः। अहो सुमधुरं बालमनोगीतम्। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिन्दी तमिल भाषा संगमम्। प्रथमं वाक्यमस्ति अस्माकं राष्ट्रिय ध्वजे त्रिवर्णाः विद्यन्ते। पहला वाक्य है हमारे राष्ट्रीय ध्वज में 3 रंग हैं। तमिल में
नमदु देशीय कोडियिल् मून्द्र वन्नम् उल्लद। द्वितीयं वाक्यमस्ति सर्वोपरि केसरवर्णः शौर्यस्य त्यागस्य च सूचको वर्तते। दूसरा वाक्य है सबसे ऊपर केसरिया रंग शौर्य एवं त्याग का सूचक है। तमिल में मुदगिल उल्ल संदन वन्नम सूर्य नय्युम त्याग तय्युम कुरिगिरद। तृतीयं वाक्यमस्ति मध्ये श्वेतवर्णः सात्विकतायाः शुचितायाः प्रतीकस्वरूपः। तीसरा वाक्य है मध्य में सफेद रंग है जो सात्विकता और पवित्रता का प्रतीक है। तमिल में नड़विल इरकुम वन्नम नमद वलिमययुम अरिवय्युम कुरिगिरद। चतुर्थं वाक्यमस्ति अधस्ततात् हरितवर्णः सुषमायाः उर्वरतायाश्च द्योतको वर्तते। चौथा वाक्य है सबसे नीचे हरा रंग है हरियाली एवं उर्वरता का द्योतक। तमिल में किळ इरकुम पच्छै वन्नम नमद आर्गयुम अरिवय्युम कुरिगिरद। पंचमं वाक्यमस्ति ध्वजस्य मध्ये चक्रम प्रगतेः प्रतीकं वर्तते। पांचवा वाक्य है झंडे के मध्य में विद्यमान चक्र प्रगति का प्रतीक है। तमिल में नड़विल इरकुम सर्करम नमद वेट्रिययुम कुरिगिरद। संस्कृत भाषाया सह तमिल भाषायाः संयोगोऽयं नूनं स्यात् आह्लादकरः ज्ञानवर्धकश्च। मित्राणि इदानीम् आन्वीक्षिकी इत्याख्ये प्रभागे अक्टोबर मासे अस्मिन् सप्ताहे घटितानाम् इतिहासगतानां घटनानाम् उल्लेखो विधीयते। अक्टोबर मासस्य 11 दिनाङ्के आधुनिक चाणक्य नाम्ना सुप्रथितस्य नानाजी देशमुखस्य जन्मदिवसः आमानितः। अक्टोबर मासस्य 15 दिनाङ्के मिसाइल मैन इति नाम्ना प्रख्यातस्य पूर्वराष्ट्रपतिनः डॉक्टर एपीजे अब्दुल कलाम वर्यस्य जन्मदिवसः परिपालितः। अस्य मासस्य 15 दिनाङ्के एव शिरडीवाले साईबाबा नाम्ना प्रथितस्य सन्तस्य पुण्यतिथिरवर्तत। अपि च अक्टोबर मासस्य 17 दिनाङ्के प्रसिद्धायाः उपन्यासकर्त्याः गौरापन्त शिवानी इत्यस्याः जन्मदिवसः अवर्तत। अयि प्रियाः श्रोतारः भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तन वेला सम्प्रति समापन्नास्ति। कार्यक्रममिमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वीयोद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतोऽस्ति संस्कृत साप्ताहिकी SANSKRITSAAPTAAHIKEE@gmail.com इति। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत्तावत् मङ्गलम्।